सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। जनादरपात्रता कथं? कश्चन राजा, सः महाकोपशीलः, सुबुद्धिः तस्य मन्त्री, स तु शासनदक्षः। अतः तस्मिन् राज्ये राजशासनम् उत्तमम् आसीत्। कदाचित् राज्ञः मनसि विचारः आगतः, राजधान्यां मम एका भव्या मूर्तिः प्रतिष्ठापनीया। ततः सः तां योजनां मन्त्रिणः पुरतः उपस्थापितवान्। किन्तु मन्त्री सुबुद्धिः एवं विचारं न अन्वमन्यत। प्रजानां प्रशंसा प्राप्तव्या चेत् प्रजोपकारकाणि कार्याणि करणीयानि, न तु एतादृशानि इति अवदत् सः। एतस्य श्रवणात् महाराजः कुपितः। प्रतिमानिर्माणं भवेत् एव इति अनुरोधं कृतवान् सः। मन्त्री तु प्रजाभिः कररूपेण दत्तं धनम् एतादृशाय कार्याय न विनियोक्तव्यम् इति दृढस्वरेण अवदत्। अन्ते क्रुद्धः राजा मम वचनं तिरस्कुर्वतः तव कियत् धार्ष्ट्यम्! त्वं मन्त्रिस्थाने स्थातुम् अनर्हः इति उक्त्वा तस्मिन्नेव दिने तं मन्त्रिस्थानात् च्यावयित्वा क्षामग्रस्तस्य जनपदस्य अधिकारित्वेन नियुक्तवान्। मन्त्री तु विना प्रतिवचनं राजाज्ञां पालयन् तं क्षामग्रस्तं प्रदेशं प्रति गतवान्। आदौ तेन क्षामग्रस्तस्य प्रदेशस्य स्थितेः अध्ययनं कृतम्। कृषिः तु न प्रवर्तते स्म क्षामकारणतः। अतः जनाः उद्योगम् इच्छन्ति स्म। सुबुद्धिः कासारस्य गभीरतायाः वर्धनं, कासारनिर्माणं, मार्गनिर्माणं, लघुजलबन्धनिर्माणम् इत्यादीनि कार्याणि आरब्धवान्। वेतनत्वेन धनम् अदत्त्वा तण्डुलधान्यादीनि दत्तवान्। बहुधा अनुनीय धनिकेभ्यः एतदर्थं धनं सङ्गृहीतवान्। अधिकं धनं दत्तवतां पूर्वजानां नाम कासारादिस्थले स्थापयिष्यते इति उद्घोषितवान्। एवं वर्षाकालात् पूर्वं बहूनि जनोपयोगिकार्याणि तेन कारितानि। दैवयोगात् वर्षाकाले उत्तमा वृष्टिः जाता। एकोऽपि जलबिन्दुः व्यर्थः यथा न भवेत् तथा कासारजलबन्धादिव्यवस्था चिन्तिता आसीत् इत्यतः वर्षाकालात् अनन्तरमपि तस्मिन् प्रदेशे जलसमृद्धिः दृष्टा। अतः सार्धैकवर्षाभ्यन्तरे सुबुद्धेः जनप्रियता सर्वत्र प्रसृता। कदाचित् राजा तं राजभवनं प्रति आनाय्य तदीयस्य मुखस्य कान्तिं दृष्ट्वा मन्त्रिपदं गतम् इति किं खेदः नास्ति भवतः? कथम् एषा सन्तृप्तिः दृश्यते भवतः मुखे इदानीमपि इति अपृच्छत्। तदा सुबुद्धिः अवदत्, महाराजा, सम्मानः अवलम्बते न पदम् अपि तु कार्याणि। क्षामग्रस्ते प्रदेशे मम वासाय सामान्या व्यवस्था अपि आदौ न आसीत्, किन्तु सुविचिन्त्य मया कृतानि कार्याणि सर्वाणि फलप्रदानि जातानि। अतः अद्य तत्रत्याः जनाः मयि महान्तम् आदरं प्रकटयन्ति।
जनानां प्रीतिः मां सन्तुष्टान्तरङ्गं करोति। अतः मन्त्रिपदवी नास्ति इति अल्पोऽपि विषादः नास्ति मयि। एतत् श्रुतवान् राजा अवगतवान् जनप्रियता सम्पादनाय किं करणीयम् इति। तस्मात् सः सुबुद्धिं पुनरपि मन्त्रिस्थाने प्रतिष्ठाप्य तस्य मार्गदर्शनेन कार्यं कुर्वन् जनादरपात्रतां गतः।